अथ श्रीसुब्रह्मण्यसहस्रनामस्तोत्रम्। ध्यानम्। ध्यायेत् षण्मुखबिन्दुकोटिसदृशं रत्नप्रभाशोभितं बालार्कद्युतिषट्किरीटविलसत्केयूरहारान्वितम् कर्णालम्बितकुण्डलप्रविलसत् गण्डस्थलाशोभितं काञ्चीकङ्कणकिङ्किणीरवयुतं शङ्कारसारोदयम्। ध्यायेद्दीप्सितसिद्धिदं शिवसुतं श्रीद्वादशाक्षं गृहं खेटं कुक्कुटमङ्कुशं च वरदं पाशं धनुश्चक्रकम् वज्रं शक्तिमसिं च शूलमभयं दोर्भिर्धृतं षण्मुखं देवं चित्रमयूरवाहनगतं चित्राम्बरालङ्कृतम्। अथ स्तोत्रम्। अचिन्त्यशक्तिरणघस्त्वक्षोभ्यस्त्वपराजितः अनाथवत्सलो मोघस्त्वशोकोऽप्यजरो भयः अत्युदारो ह्यगरस्त्वग्रगण्यो द्विजासुतः अनन्तमहिमापारोऽनन्तसौख्यप्रदो व्ययः अनन्तमोक्षदोऽनादिरप्रमेयोऽक्षरोच्युतः अकल्मषोऽभिरामोऽघ्रधुर्यश्चामितविक्रमः अनाथनाथो ह्यमलो ह्यप्रमत्तोऽमरप्रभुः अरिन्दमोऽखिलाधारस्त्वणिमादिगुणोऽग्रणीः अचञ्चलोऽमरस्तुत्यो ह्यकलङ्कोऽमिताशनः अग्निभूरनवद्याङ्गो ह्यद्भुतोऽभीष्टदायकः अतीन्द्रियो प्रमेयात्मा ह्यदृश्यो व्यक्तलक्षणः आपद्विनाशकस्त्वार्य आढ्य आगमसंस्तुतः आर्तः संरक्षणस्त्वाद्य आनन्दस्त्वार्यसेवितः आश्रितेष्टार्थवरद आनन्द्यार्थफलप्रदः आश्चर्यरूप आनन्द आपन्नार्तिविनाशनः इभवक्त्रानुजस्त्विष्ट इभासुरहरात्मजः इतिहासश्रुतिस्तुत्य इन्द्रभोगफलप्रदः इष्टापूर्तफलप्राप्तिरिष्टेष्टवरदायकः इहामुत्रेष्टफलद इष्टदस्त्विन्द्रवन्दितः ईडनीयस्त्वीशपुत्र ईप्सितार्थप्रदायकः इति भीतिहरश्चेढ्य ईषणात्रयवर्जितः उदारकीर्तिरुद्योगी चोत्कृष्टोरुपराक्रमः उत्कृष्टशक्तिरुत्साह उदारश्चोत्सवप्रियः उज्जृम्भ उद्भवश्चोग्र उदग्रश्चोग्रलोचनः उन्मत्त उग्रशमण उद्वेगघ्नोरगेश्वरः उरुप्रभावश्चोदीर्ण उमापुत्र उदारधीः ऊर्ध्वरेतःसुतस्तूर्ध्व गतिदस्तूर्जपालकः ऊर्जितस्तूर्ध्वगस्तूर्ध्व ऊर्ध्वलोकैकनायकः ऊर्जिवानूर्जितोदार ऊर्जितोर्जितशासनः ऋषिदेवगणस्तुत्य ऋणत्रयविमोचनः ऋजुरूपो हृजुकर ऋजुमार्गप्रदर्शनः ऋतम्भरो हृजुप्रीत ऋषभस्वृद्धिदस्वृतः लुलितोद्धारको लूतभवपाशप्रभञ्जनः एणाङ्कधरसत्पुत्र। एक एनो विनाशनः। ऐश्वर्यदश्चैन्द्रभोगी चैतिह्यश्चैन्द्रवन्दितः। ओजस्वी चौषधिस्थानम् ओजोदश्चौदनप्रदः। औदार्यशील औमेय औग्र औन्नत्यदायकः। औदार्य औषधकर औषधं चौषधाकरः। अंशुमाल्यंशुमालीढ्य अम्बिकातनयोन्नदः। अन्धकारी सुतोऽन्धत्वहारी चाम्बुजलोचनः। अस्तमायो मराधीशो ह्यस्पष्टो स्तोकपुण्यदः। अस्तामित्रोस्तरूपश्चास्खलत्सुगतिदायकः। कार्तिकेयः कामरूपः कुमारः क्रौञ्चदारणः। कामदः कारणं काम्यः कमनीयः कृपाकरः। काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः। कीर्तिकृत्कुकुटधरः कूटस्थः कुवलेक्षणः। कुङ्कुमाङ्गः क्लमहरः कुशलः कुकुटध्वजः। कुशानुसम्भवः क्रूरः क्रूरघ्नः कलितापहृत्। कामरूपः कल्पतरुः कान्तः कामितदायकः। कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः। कलुषघ्नः क्रियाशक्तिः कठोरः कवचीकृती। कोमलाङ्गः कुशप्रीतः कुत्सितघ्नः कलाधरः। ख्यातः खेटधरः खड्गी खट्वाङ्गी खलनिग्रहः। ख्यातिप्रदः केचरेशः ख्यातेहः केचरस्तुतः। खरतापहरः कस्थः केचरः केचराश्रयः। खण्डेन्दुमौलितनयः केलः केचरपालकः। कस्थलः खण्डितार्कश्च खेचरी जनपूजितः। गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गृहः। गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः। गतिप्रदो गुणनिधिर्गम्भीरो गिरिजात्मजः। गूढरूपो गदहरो गुणाधीशो गुणाग्रणीः। गोधरो गहनो गुप्तो गर्भघ्नो गुणवर्धनः। गुह्यो गुणज्ञो गीतिज्ञो गतातङ्को गुणाश्रयः। गद्यपद्यप्रियो गुण्यो गोस्तुतो गगनेचरः। गणनीयचरित्रश्च गतक्लेशो गुणार्णवः। घूर्णिताक्षो घृणिनिधिर्घनगम्भीरघोषणः। घण्टानादप्रियो घोषो घोराघौघविनाशनः। घनानन्दो घर्महन्ता घृणावान् घृष्टिपातकः। घृणी घृणाकरो घोरो घोरदैत्यप्रहारकः। घटितैश्वर्यसन्दोहो घणार्थो घणसङ्क्रमः। चित्रकृच्चित्रवर्णश्च चञ्चलश्चपलद्युतिः। चिन्मयश्चित्स्वरूपश्च चिरानन्दश्चिरन्तनः। चित्रकेलिश्चित्रतरश्चिन्तनीयश्चमत्कृतिः। चोरघ्नश्चतुरश्चारुश्चामीकरविभूषणः। चन्द्रार्ककोटिसदृशश्चन्द्रमौलितनूभवः। छादिताङ्गश्छद्महन्ता छेदिताखिलपातकः। छेदीकृततमः क्लेशश्छत्रीकृतमहायशाः। छादिताशेषसंस्थापश्चरितामृतसागरः। छन्नत्रैगुण्यरूपश्च छातेहश्छिन्नसंशयः। छन्दोमयश्छन्दगामी छिन्नपाशश्छविश्छदः। जगद्धितो जगत्पूज्यो जगज्ज्येष्ठो जगन्मयः। जनको जाह्नवीसूनुर्जितामित्रो जगद्गुरुः। जयी जितेन्द्रियो जैत्रो जरामरणवर्जितः। ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः। जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः। जम्भारी वन्द्यो जयदो जगञ्जनमनोहरः। जगदानन्दजनको जनजाढ्यापहारकः। जपाकुसुमसङ्काशो जनलोचनशोभनः। जनेश्वरो जितक्रोधो जनजन्मनिबर्हणः। जयदो जन्तुतापघ्नो जितदैत्यमहाव्रजः। जितमायो जितक्रोधो जितसङ्गो जनप्रियः। झञ्झानिलमहावेगो झरिताशेषपातकः। जर्झरीकृतदैत्यौघो झल्लरीवाद्यसम्प्रियः। ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः। टङ्कारनृतविभवः टङ्कवज्रध्वजाङ्कितः। टङ्किताखिललोकश्च टङ्कितैनस्तमो रविः। डम्बरप्रभवो डम्भो डम्बो डमरुकप्रियः। डमरोत्कटसन्नादो डिम्बरूपस्वरूपकः। ढक्कानादप्रीतिकरो ढालितासुरसङ्कुलः। ढौकीतामरसन्दोहो ढुण्ढिविघ्नेश्वरानुजः। तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः। त्रयीमयस्त्रिकालज्ञस्त्रिमूर्तिस्त्रिगुणात्मकः। त्रिदशेशस्तारकारिस्तापघ्नस्तापसप्रियः। तुष्टिदस्तुष्टिकृत्तीक्ष्णस्तपोरूपस्त्रिकालवित्। स्तोतास्तव्यस्तव प्रीतस्तुतिस्तोत्रं स्तुतिप्रियः। स्थितस्थायी स्थापकश्च स्थूलसूक्ष्मप्रदर्शकः। स्थविष्ठस्थविरस्थूलस्थानदस्थैर्यधस्थिरः। दान्तो दयापरो दाता दुरितघ्नो दुरासदः। दर्शनीयो दयासारो देवदेवो दयानिधिः। दुराधर्षो दुर्विगाह्यो दक्षो दर्पणशोभितः। दुर्धरो दानशीलश्च द्वादशाक्षो द्विषट्भुजः। द्विषट्कर्णो द्विषट्बाहुर्दीनसन्तापनाशनः। दन्दशूकेश्वरो देवो दिव्यो दिव्याकृतिर्दमः। दीर्घवृतो दीर्घबाहुर्दीर्घदृष्टिर्दिवस्पतिः। दण्डो दमयिता दर्पो देवसिंहो दृढव्रतः। दुर्लभो दुर्गमो दीप्तो दुष्प्रेक्ष्यो दिव्यमण्डनः। दुरोदरघ्नो दुःखघ्नो दुरारिघ्नो दिशाम्पतिः। दुर्जयो देवसेनेशो दुर्ज्ञेयो दुरतिक्रमः। दम्भो दृप्तश्च देवर्षि दैवज्ञो दैवचिन्तकः। धुरन्धरो धर्मपरो धनदो धृतिवर्धनः। धर्मेशो धर्मशास्त्रज्ञो धन्वी धर्मपरायणः। धनाध्यक्षो धनपतिर्धृतिमान् धूतकिल्बिषः। धर्महेतुर्धर्मशूरो धर्मकृद्धर्मविद्ध्रुवः। धाता धीमान् धर्मचारी धन्यो धुर्यो धृतव्रतः। नित्योत्सवो नित्यतृप्तो निर्लेपो निश्चलात्मकः। निरवद्यो निराधारो निष्कलङ्को निरञ्जनः। निर्ममो निरहङ्कारो निर्मोहो निरुपद्रवः। नित्यानन्दो निरातङ्को निष्प्रपञ्चो निरामयः। निरवद्यो निरीहश्च निर्दर्शो निर्मलात्मकः। नित्यानन्दो निर्जरेशो निस्सङ्गो निगमस्तुतः। निष्कण्टको निरालम्बो निष्प्रत्यूहो निरुद्भवः। नित्यो नियतकल्याणो निर्विकल्पो निराश्रयः। नेता निधिर्नैकरूपो निराकारो नदीसुतः। पुलिन्दकन्यारमणः पुरुजित्परमप्रियः। प्रत्यक्षमूर्तिः प्रत्यक्षः परेशः पूर्णपुण्यदः। पुण्याकरः पुण्यरूपः पुण्यः पुण्यपरायणः। पुण्योदयः परं ज्योतिः पुण्यकृत् पुण्यवर्धनः। परानन्दः परतरः पुण्यकीर्तिः पुरातनः। प्रसन्नरूपः प्राणेशः पन्नगः पापनाशनः। प्रणतार्तिहरः पूर्णः पार्वतीनन्दनः प्रभुः। पूतात्मा पुरुषः प्राणः प्रभवः पुरुषोत्तमः। प्रसन्नः परमस्पष्टः परः परिवृढः परः। परमात्मा परब्रह्म परार्थः प्रियदर्शनः। पवित्रः पुष्टिदः पूर्तिः पिङ्गलः पुष्टिवर्धनः। पापहारी पाशधरः प्रमथासुरशिक्षकः। पावनः पावकः पूज्यः पूर्णानन्दः परात्परः। पुष्कलः प्रवरः पूर्वः पितृभक्तः पुरोगमः। प्राणदः प्राणिजनकः प्रदिष्टः पावकोद्भवः। परब्रह्मस्वरूपश्च परमैश्वर्यकारणं। परर्धिदः पुष्टिकरः प्रकाशात्मा प्रतापवान्। प्रज्ञापरः प्रकृष्टार्थः पृथुः पृथुपराक्रमः। फणीश्वरः फणिवरः फणामणिविभूषणः। फलदः फलहस्तश्च फुल्लाम्बुजविलोचनः। फडुचाटितपापौघः फणिलोकविभूषणः। बाहुलेयो बृहद्रूपो बलिष्ठो बलवान् बली। ब्रह्मेश विष्णुरूपश्च बुद्धो बुद्धिमतां वरः। बालरूपो ब्रह्मगर्भो ब्रह्मचारी बुधप्रियः। बहुश्रुतो बहुमतो ब्रह्मण्यो ब्राह्मणप्रियः। बलप्रमथनो ब्रह्मा बहुरूपो बहुप्रदः। बृहद्भानुतनूद्भूतो बृहत्सेनो बलेशयः। बहुबाहुर्बलश्रीमान् बहुदैत्यविनाशकः। बिलद्वारान्तरालस्थो बृहच्छक्तिधनुर्धरः। बालार्कद्युतिमान् बालो बृहद्वाक्षा बृहद्धनुः। भव्यो भोगीश्वरो भाव्यो भवनाशो भवप्रियः। भक्तिगम्यो भयहरो भावज्ञो भक्तसुप्रियः। भुक्तिमुक्तिप्रदो भोगी भगवान् भाग्यवर्धनः। भ्राजिष्णुर्भावनो भर्ता भीमो भीमपराक्रमः। भूतिदो भूतिकृद्भोक्ता भूतात्मा भुवनेश्वरः। भावको भीकरो भीष्मो भावकेष्टो भवोद्भवः। भवतापप्रशमनो भोगवान् भूतभावनः। भोज्यप्रदो भ्रान्तिनाशो भानुमान् भुवनाश्रयः। भूरिभोगप्रदो भद्रो भजनीयोऽभिषक्वरः। महासेनो महोदारो महाशक्तिर्महाद्युतिः। महाबुद्धिर्महावीर्यो महोत्साहो महाबलः। महाभोगी महामायी मेधावी मेखली महान्। मुनिस्तुतो महामान्यो महानन्दो महायशाः। महोर्जितो माननिधिर्मनोरथफलप्रदः। महोदयो महापुण्यो महाबलपराक्रमः। मानदो मतिदो माली मुक्तामालाभिभूषणः। मनोहरो महामुख्यो महर्धिर्मूर्तिमान् मुनिः। महोत्तमो महोपायो मोक्षदो मङ्गलप्रदः। मुदाकरो मुक्तिदाता महाभोगो महोरगः। यशस्करो योगयोनिर्योगेष्टो यमिनां वरः। यशस्वी योगपुरुषो योग्यो योगनिधिर्यमी। यतिसेव्यो योगयुक्तो योगवेद्योगसिद्धितः। यन्त्रो यन्त्री च यन्त्रज्ञो यन्त्रवान् यन्त्रवाहकः। यातनारहितो योगी योगीशो योगिनां वरः। रमणीयो रम्यरूपो रसज्ञो रसभावनः। रञ्जनो रञ्जितो रागी रुचिरो रुद्रसम्भवः। रणप्रियो रणोदारो रागद्वेषविनाशनः। रत्नार्ची रुचिरो रम्यो रूपलावण्यविग्रहः। रत्नाङ्गदधरो रत्नभूषणो रमणीयकः। रुचिकृद्रोचमानश्च रञ्जितो रोगनाशनः। राजीवाक्षो राजराजो रक्तमाल्यानुलेपनः। राजद्वेदागमस्तुत्यो रजःसत्त्वगुणान्वितः। रजनीशकलारम्यो रत्नकुण्डलमण्डितः। रत्नसन्मौलिशोभाढ्यो रणन्मञ्जीरभूषणः। लोकैकनाथो लोकेशो ललितो लोकनायकः। लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः। लोकबन्धुर्लोकधाता लोकत्रयमहाहितः। लोकचूडामणिर्लोकवन्द्यो लावण्यविग्रहः। लोकाध्यक्षस्तु लीलावान् लोकोत्तरगुणान्वितः। वरिष्ठो वरदो वैद्यो विशिष्टो विक्रमो विभुः। विबुधाग्रचरो वश्यो विकल्पपरिवर्जितः। विपाशो विगतातङ्को विचित्राङ्गो विरोचनः। विद्याधरो विशुद्धात्मा वेदाङ्गो विबुधप्रियः। वचस्करो व्यापकश्च विज्ञानी विनयान्वितः। विद्वत्तमो विरोधिघ्नो वीरो विगतरागवान्। वीतभावो विनीतात्मा वेदगर्भो वसुप्रदः। विश्वदीप्तिर्विशालाक्षो विजितात्मा विभावनः। वेदवेद्यो विधेयात्मा वीतदोषश्च वेदवित्। विश्वकर्मा वीतभयो वागीशो वासवार्चितः। वीरध्वंसो विश्वमूर्तिर्विश्वरूपो वरासनः। विशाखो विमलो वाग्मी विद्वान् वेदधरो वटुः। वीरचूडामणिर्वीरो विद्येशो विबुधाश्रयः। विजयी विनयी वेत्ता वरीयान् विरजावसुः। वीरघ्नो विज्वरो वेद्यो वेगवान् वीर्यवान् वशी। वरशीलो वरगुणो विशोको वज्रधारकः। शरजन्मा शक्तिधरः शत्रुघ्नः शिखिवाहनः। श्रीमान् शिष्टः शुचिः शुद्धः शाश्वतो श्रुतिसागरः। शरण्यः शुभदः शर्म शिष्टेष्टः शुभलक्षणः। शान्तः शूलधरः श्रेष्ठः शुद्धात्मा शङ्करः शिवः। शितिकण्ठात्मजः शूरः शान्तिदः शोकनाशनः। षण्मातुरः षण्मुखश्च षड्गुणैश्वर्यसंयुतः। षट्चक्रस्थः षडूर्मिघ्नः षडङ्गः श्रुतिपारगः। षड्भावरहितः षट्कः षट्शास्त्रस्मृतिपारगः। षड्वर्गदाता षड्ग्रीवः षडरिघ्नः षडाश्रयः। षट्किरीटधरः श्रीमान् षडाधारः षट्क्रमः। षट्कोणमध्यनिलयः षण्डत्वपरिहारकः। सेनानी सुभगस्कन्धः सुरानन्दः सतां गतिः। सुब्रह्मण्यः सुराध्यक्षः सर्वज्ञः सर्वधः सुखी। सुलभः सिद्धिदः सौम्यः सिद्धेशः सिद्धिसाधनः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिसाधुः सुरेश्वरः। सुभुजः सर्वदृक्साक्षी सुप्रसादः सनातनः। सुधापते स्वयं ज्योतिः स्वयंभूः सर्वतोमुखः। समर्थः सत्कृतिः सूक्ष्मः सुघोषः सुखदः सुहृत्। सुप्रसन्नः सुरश्रेष्ठः सुशीलः सत्यसाधकः। सम्भाव्यः सुमना सेव्यः सकलागमपारगः। सुव्यक्तः सच्चिदानन्दः सुवीरः सुजनाश्रयः। सर्वलक्षणसम्पन्नः सत्यधर्मपरायणः। सर्वदेवमयः सत्यः सदा मृष्टान्नदायकः। सुधापि सुमतिः सत्यः सर्वविघ्नविनाशनः। सर्वदुःखप्रशमनः सुकुमारः सुलोचनः। सुग्रीवः सुधृतिः सारः सुराराध्यः सुविक्रमः। सुरारिघ्नः स्वर्णवर्णः सर्पराजः सदा शुचिः। सप्तार्चिभूः सुरवरः सर्वायुधविशारदः। हस्तिचर्माम्बरसुतो हस्तिवाहनसेवितः। हस्तचित्रायुधधरो हृताघो हसिताननः। हेमभूषो हरिद्वर्णो हृष्टिदो हृष्टिवर्धनः। हेमाद्रिभिद्धंसरूपो हुङ्कारहतकिल्बिषः। हिमाद्रिजातातनुजो हरिकेशो हिरण्मयः। हृद्यो हृष्टो हरिसखो हंसो हंसगतिर्हविः। हिरण्यवर्णो हितकृद्धर्षदो हेमभूषणः। हरप्रियो हितकरो हतपापो हरोद्भवः। क्षेमदः क्षेमकृत्क्षेम्यः क्षेत्रज्ञः क्षामवर्जितः। क्षेत्रपालः क्षमाधारः क्षेमक्षेत्रः क्षमाकरः। क्षुत्रघ्नः क्षान्तिदः क्षेमः क्षितिभूषः क्षमाश्रयः। क्षालिताघः क्षितिधरः क्षीणसंरक्षणक्षमः। क्षणभङ्गुरसन्नद्ध घनशोभिकपर्दकः। क्षितिभृन्नाथतनया मुखपङ्कजभास्करः। क्षतायितः क्षरः क्षान्ता क्षतदोषः क्षमानिधिः। क्षपिताखिलसन्तापः क्षपानाथसमाननः। इति नाम्नां सहस्राणि षण्मुखस्य च नारद। यः पठेच्छृणुयाद्वापि भक्तियुक्तेन चेतसा। स सद्यो मुच्यते पापैर्मनोवाकायसम्भवैः। आयुर्वृद्धिकरं पुंसां स्थैर्यवीर्यविवर्धनम्। वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति। तस्मात् सर्वात्मना ब्रह्मन् नियमेन जपेत् सुधीः। इति श्रीसुब्रह्मण्यसहस्रनामस्तोत्रं सम्पूर्णम्। ॐ शरवणभव। ॐ।